सितं द्विभुजमेव चतुर्भुजं च त्वां भक्ति धर्मदयं शरणं प्रपद्ये। ब्रह्मसूत्र भाष्य रत्न प्रथमाध्यायस्य तृतीये पादे अष्टमं मध्वधिकरणं मध्वादिष्वसंभवादनधिकारं जैमिनिः ज्योतिषिभावाच्च भावन्तु बादरायणोऽस्तिः इति सूत्रत्रयात्मकम् इदं मध्वधिकरणम्। अत्र छान्दोग्योक्ता मधुविद्या चिन्त्यते। इतः प्राक्तने अधिकरणे देवताधिकरणे देवानाम् अधिकारो अस्ति न वा इति विचारः कृतः। ब्रह्मविद्यायां किमिन्द्रादयो देवाः अधिकारिणः उत न इति। तत्र तेषु इन्द्रादिषु उपासनयोग्यतायाः एवम् अर्थित्वस्य च सत्त्वात् तेऽपि अधिकारिणो भवितुमर्हति अर्हन्ति इति निर्णयः कृतः। इदानीं मधुविद्यादि असौ वा आदित्यो देवमधु इत्याद्युपक्रम्य या मधुविद्या प्रोक्ता तत्र आदित्यवस्वादीनाम् उपास्यत्वं श्रूयते। तर्हि मधुविद्यादिषु एतेषु एतासु आदित्यवस्वादीनाम् अधिकारो अस्ति न वा इति चिन्त्यते। अत्र उपास्यः एव आदित्यः, उपास्यस्य तस्य आदित्यस्य अस्यां विद्यायाम् उपासकत्वं सम्भवति वा न वा इति। यतोहि स्वस्य स्वविषयकविद्यायाः विद्यायां स्वस्यैव उपासकत्वं कथं सम्भवति? अतः अन्ये एव उपासकाः भवेयुः, स्वयं तु न खलु इति सन्देहस्य मूलम्। अत्र छान्दोग्ये असौ वा आदित्यो देवमधु इत्यारभ्य तद्यत् प्रथमं तद्वसव उपजीवन्ति इत्युक्त्वा स य एतदेवमृतं वेद स य एतदेवम् अमृतं वेद वसूनामेवैको भूत्वा अग्निनैव अग्निना एव मुखेन एतदेव अमृतं दृष्ट्वा तृप्यति। अत्र आदित्यो देवमधु देवानां मध्ये मधुरूपेण मधुरगुणविशिष्टत्वेन रूपेण विद्यमानः अयम् आदित्यः इति तम् आदित्यम् एते वसवः उपजीवन्ति, वस्वादिदेवाः तम् आदित्यमेव उपजीव्य उपासनादिकं कुर्वन्ति। तत्र देवमधु अयम् आदित्यः तस्य उपासनं कुर्वन्ति एते वस्वादयः उपजीवनं कुर्वन्तः। एवम् एतादृशमधुविद्यां यः विजानाति तादृशः एतादृशं मधुस्वरूपम् आदित्यं दृष्ट्वा
अमृत शब्द वाच्यं च एनम आलोक्य सुतृप्तो भवति संतुष्टो भवति इति च उपदिशति श्रुति ही छांदोग्योपनिषद। अत्र श्रुति संपादितं कर्म एवञ्च आदित्यः अयं देवमधु इत्युक्तत्वात् मधु इति चेत् रसस्वरूपं तत् अयम् आदित्यः अपि मधुवत् रसाधारभूतः इति चेत् अयं मधुमयः रसस्वरूपः यो रसं प्रयच्छति सः मधुररसं प्रययो मधुररसं प्रयच्छति सः माधुर्यगुणयुक्तः रस्यः भवति श्रमं नानुभुङ्क्ते पूर्वं विद्यमानाः अपि श्रमाः परिश्रमाः क्लेशाः सर्वे अपि मुक्ताः एव भवन्ति। अतः अयम् आदित्यः मधुमयः रसमयः आनन्दमयः स्वोपासकेभ्यः यः आदित्यमुपास्ते तादृशाय एषः सौख्यं माधुर्यम् आनन्दञ्च प्रयच्छति इत्यर्थः। तदानीमेव एषः मधुमयः भवितुमर्हति। तादृशस्य मधुमयस्य आदित्यस्य पूर्वदक्षिणपश्चिमोत्तरोर्ध्वांशान् वसुरुद्र आदित्यमरुत्साध्यानां साध्यनाम्नाहं वेदगण देवगणानां भोग्यत्वेन अभिधाय। अयम् आदित्यः देवानां मधुः। केषां देवानां? वसुः रुद्रः आदित्यः मरुत् एवं साध्यः एते पञ्च। पूर्वतः एकः, दक्षिणतः अपरः, पश्चिमतः अपरः, उत्तरतः अपरः, चत्वारः अभवन्। ऊर्ध्वतः अन्यः आहत्य पञ्च। एते देवाः सर्वेपि एनम् आदित्यं परीतः भूत्वा रसस्वरूपम् एनं पिबन्ति, पास्यन्ति, अनुभवन्ति, सर्वदा पश्यन्तो भवन्ति मधुमयत्वात्। एवञ्च एतेषां वसुरुद्रादीनां कृते अयम् आदित्यः भोग्यः जातः, यतोहि मधुविशेषः रसमयः तत्तु भोग्ये एव भवति खलु। अतः तादृशं भोग्यत्वं नाम सकलदेवभोग्यत्वम् आदित्ये भणितम्। तैः भुज्यमान आकारेण आदित्यांशान् उपास्यानुपदिश्य तानेव आदित्यांशान् तथा भूतान् प्राप्य अनुपदिशति। एवम् एवमादिषु उपासनेषु भस्मादित्यानाम् अधिकारो अस्ति न वा इति संशयः। तैर्भुज्यमान आकारेण आदित्यांशान् ते किं कुर्वन्ति देवाः? आदित्यस्य उपभोगं कुर्वन्ति। उपदिश उपभुज्य उपदेशं कुर्वन्ति।